श्रीमद्भगवद्गीता अध्याय पहलो अर्जुन विषाद योग। धृतराष्ट्रवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामका पाण्डवाश्चैव किमकुर्वत संजय। संजय उवाच दृष्ट्वा तु पाण्डवानीकं योधं दुर्योधनस्तथा आचार्यम् उपसंगम्य राजा वचनमब्रवीत्। पश्येतां पाण्डुपुत्राणाम् आचार्य महतीं च मां योधां द्रुपदपुत्रेण तव शिष्येण धीमताम्। अत्र महेशाशा भीमार्जुनसमायुधि युधानो विराटश्च द्रुपदश्च महारथः। दृष्टकेतुश्च कीतानः काशीराजश्च वीर्यवान् पुरोजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः जगृषु च सर्वेषु यथा भागम् अवस्थिता भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्योच्चे शङ्खं दद्मो प्रतापवान्। ततः शङ्खाश्च पेयश्च बलवान् खगोमुखः सहसैवाभ्यहं यन्तः ससप्तस्तो मुलोभवः। ततः श्वेते हर्ये युक्ते महन्ये स्यन्दने स्थितो माधवः पाण्डवश्चैव दिव्यो शङ्खो मृदत्पदो। पञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जय